संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। मम नाम रमेशकुमार पाण्डेयः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिः। वयमद्य अस्मिन् पाठे ध्वन्यालोकस्य परिचयम् आधृत्य चर्चां कुर्मः। अत्र ये विषयाः अन्ये आगच्छन्ति पाठ्यक्रमे तेषु प्रस्तावना, प्रस्थानं संप्रदायश्च, ततः परं काव्याधिकरणम्, अनन्तरं रसो ध्वनिश्च, ध्वन्यालोकस्य प्रतिपाद्याः विषयाः, ततः परं भूमिका आगच्छति। तत्र प्रथमोद्योतः मङ्गलाचरणं, प्रतिज्ञावाक्यं, पुनः प्रतीयमानार्थस्वरूपं, ध्वनिलक्षणं, ध्वनेः अभाववादिनाम् उत्तरं, पुनः द्वितीयोद्योतः ध्वनेर्व्यङ्ग्यमुखेन भेदाः, पुनः तृतीयोद्योतः तत्र व्यञ्जकमुखेन ध्वनेर्भेदाः, पुनः चतुर्थोद्योतः तत्र ध्वनेः प्रयोजनानन्तरनिरूपणं, पुनः प्रबन्धे अङ्गीरसः, वाच्यार्थापेक्षया अर्थानन्त्यं, संवादः, अनन्तरं पुनः ध्वन्यालोकानुसारेण ध्वनिकाव्यभेदानां तालिका, व्यञ्जनाव्यापारदृष्ट्या ध्वनिभेदाः, व्यङ्ग्यार्थदृष्ट्या ध्वनिभेदाः, पुनः व्यञ्जकदृष्ट्या ध्वनिभेदाः। इदानीं प्रस्तावना प्रस्तूयते। ध्वन्यालोकः काश्मीरनरेशस्य अवन्तिवर्मणः राज्यकाले स्थितेन आनन्दवर्धनेन व्यरचि। आनन्दवर्धनस्य समयं यावत् काव्यचिन्तनपरम्परायाम् अनेके ग्रन्थाः प्रणीताः आसन्। विशेषरूपेण भरत, भामह, दण्डी, उद्भट, वामनानां कृतयः प्रणीताः आसन्। मुनिना भरतेन नाट्यशास्त्रं प्रणीतं, भामहेन काव्यालङ्कारः कृतः, दण्डिना काव्यादर्शः निर्मितः, उद्भटेन काव्यालङ्कारसारसङ्ग्रहः प्रणीतः, वामनेन काव्यालङ्कारसूत्रवृत्तिः कृता। केचन विद्वांसो भामहात् प्राक् दण्डिनः कालं स्वीकुर्वन्ति। ध्वन्यालोकनिर्मितिसमये साहित्यपरिवेशः एवम् आसीत्। तत्र कवितायां श्लेषस्य प्रभावः, विद्यास्थानेषु पुराणात्मकस्य वेदाङ्गस्य साधनायां प्राक्तनपाञ्चरात्रीयवैष्णवभक्तेः दर्शने शून्यवादविरोधे अद्वैतवादविजयस्य, तथा च काश्मीरशैव अद्वैतप्राग्भावस्य भाषादृष्ट्या प्राकृत अपभ्रंशयोः परिशिष्टेन समृद्धस्य, तथा च कालिदासात् माघबाणं यावत् प्राञ्जलपटुकवीनां विविध अभिव्यक्तिपरिष्कृतस्य लौकिकसंस्कृतस्य संस्कृतिषु भारतवर्षस्य उदीच्यसंस्कृतेः सभ्यतासु ललितसंयतव्यवहारस्य समाजसभ्यतायाः एवं तावत् आचार्येण रेवाप्रसादद्विवेदिना स्वकीये आनन्दवर्धने इत्यस्मिन् ग्रन्थे प्रतिपादितम्। आचार्येण भरतेन नाट्यदृष्ट्या विशालकायो ग्रन्थो नाट्यशास्त्रं व्यलेखि। काव्यस्य दृश्यश्रव्यभेदौ वर्तेते। अतो दृश्यकाव्यविवेचने सहजरूपेण श्रव्यकाव्यस्य अपि तत्त्वानि तत्र सङ्केतितानि सन्ति। पूर्वसङ्केतित आचार्याणां काव्यतत्त्वचिन्तनम् एवम् आसीत्। एतेषु एव आचार्येषु भरतेन काव्यस्य चत्वारो धर्माः वर्णिताः। तत्र रसः, भूषणम् अर्थात् लक्षणं, दोषाभावो गुणो वा, अलङ्कारः, दण्डिनः वामनं यावत् एकम् एव नवीनं तत्त्वं प्राप्यते, तदस्ति काव्यस्वरूपं। मृदुललितपदाढ्यं गूढशब्दार्थहीनम् इत्यादौ काव्यस्वरूपं नाट्यशास्त्रे अपि सङ्केतितं, किन्तु विशेषरूपेण स्पष्टतया काव्यस्य लक्षणं, हेतुः, प्रयोजनञ्च
भामः वामनादिषु प्राप्यते। फलतः भामहतः वामनं यावत् काव्यतत्त्वदिशा काव्यशोभायाः कर्तारो धर्माः गुणाः तदतिशयहेतवस्त्वलङ्काराः इति रूपेण गुणाः अलङ्काराश्च स्वीकृताः। नाट्यशास्त्रे 10 गुणाः प्रतिपादिताः आसन्। श्लेषः प्रसादः समता समाधिर्माधुर्यमोजः पदसौकुमार्यम् अर्थस्य च व्यक्तिरुदारता च कान्तिश्च काव्यार्थगुणादशैते। किन्तु भामहेन 3 गुणाः ओजः माधुर्यं प्रसादश्च स्वीकृताः। भामहः कथयति यत् इति वाचामलङ्काराः पञ्चैवान्यैरुदाहृताः। एतेन सिद्ध्यति यत् दण्डिनः प्राक् भामहाचार्यस्य स्थितिः, यतो हि बहवः अलङ्काराः दण्डिना निरूपिताः सन्ति। भरतमुनिना दोषाभावाः गुणरूपेण स्वीकृताः, किन्तु वामनेन तत्सिद्धान्तं परिवर्त्य गुणाभावाः दोषरूपेण स्वीकृताः। दण्डिना गुणसंहतिः मार्गरूपेण स्वीकृता, वामनेन सा रीतिः इति कथिता। उद्भटः पुनः अलङ्कारेषु गणिते अनुप्रासे वर्णमैत्रीं स्वीकृत्य वृत्तिनामकं नूतनं तत्त्वं कथितवान्। एवं भामहात् वामनं यावत् काव्यतत्त्वानि 4 जातानि: गुणः, अलङ्कारः, रीतिः, वृत्तिश्च। प्रस्थानसम्प्रदायदिशा प्राक्तनैः च कापि चर्चा न कृता। प्रस्थानं सम्प्रदायश्च इदानीं विचार्यते। वस्तुतः काव्यतत्त्वचिन्तने सम्प्रदायप्रस्थानसदृशी स्थितिर्न दृश्यते, यतो हि एकं तत्त्वम् अन्यस्य विरोधं न करोति। अग्निपुराणकारः संक्षेपात् वाक्यमिष्टार्थविवच्छिन्ना पदावली इति प्रोक्तवान्, किन्तु दण्डिना शरीरं तावदिष्टार्थव्यवच्छिन्ना पदावली इति। अत्र शरीरशब्दप्रयोगेण काव्यस्य मानवीकरणं सञ्जातम्। अतः तदात्मतत्त्वरूपेण यत्तत्त्वं प्रतिपादितं तस्य प्रस्थानम् अथवा सम्प्रदायः इति नाम्ना निर्धारणाय प्रवृत्तिः जाता। यथा मानवशरीरे आत्मा प्रामुख्यं भजते, तथैव काव्यशरीरे प्रमुखम् आह्लादकं तत्त्वं किमिति साधयितुम् आचार्याणां संरम्भो विद्यते। प्रथमतः वामनेन रीतिरात्मा काव्यस्य इति उक्तम्। सः काव्यशब्दोऽयं गुणालङ्कारसंस्कृतयोः शब्दार्थयोः वर्तते इति रूपेण अधिकरणकारकप्रयोगं कुर्वता काव्याधिकरणं गुणालङ्कारसंस्कृतौ शब्दार्थौ अमनुत। पुनश्च काव्यशोभायाः कर्तारो धर्माः गुणा इति प्रोक्त्वा रीतेः आत्मत्वम् उद्घोषितं। ग्रन्थविभाजनमपि अधिकरणनाम्ना अकरोत्। काव्ये नाट्ये च परम् आह्लादकतत्त्वं रस इति भरतमुनिना प्रतिपादितम् आसीत्। विभावानुभावव्यभिचारिसंयोगात् रसनिष्पत्तिः इति तत्सूत्रं, यत्र विभावनादिव्यापारेण रसस्य स्थितिः। न अत्र शृङ्गारादिशब्दकथनेन शृङ्गारादिरसानुभूतिः मान्या। वस्तुतः विभावानुभावव्यभिचारिस्थितिः प्रायशः नाट्ये क्वचिच्च महाकाव्यादिषु भवति। अतः रसं स्वीकुर्वता आनन्दवर्धनेन आत्मतत्त्वरूपेण काव्यस्य एकः विशिष्टः प्रकारः ध्वनिः प्रतिपादितः। ध्वनिप्रतिपादने तेन अलङ्काराधारः वाच्यः अपि आत्मतत्त्वरूपेण प्रतिपादितः, तथा च प्रतीयमानः अपि सः ध्वनेः आधारभूतः। एवं काव्ये रसालङ्कारयोः उचितं स्थानं प्रतिपादयता ध्वनेः एतयोः अभिसम्बन्धः स्थापितः। सहृदये यद् उद्योत्यते ध्वन्यते इत्यस्य अर्थात् सहृदयमनः प्रीतये अनुभूतिदिशा ध्वनेः स्वरूपं प्रतिपादितम्। अतः ग्रन्थविभाजनं
तेन उद्योतनाम्ना कृतम्। अधिकरणदिशा ततः अनुभूतिदिशा च विमर्शं सम्पन्नं विलोक्य कुन्तकेन उन्मेषदिशा काव्यसर्जनदिशा इति तात्पर्यं विचारः कृतः। अतः स्वग्रन्थस्य विभाजनम् अपि उन्मेषनाम्ना कृतः। वक्रा उक्तिः इति वक्रोक्तिः तेन काव्यजीवितम् उद्घोषितम्। आङ्ग्लभाषया प्रणीतासु कृतिषु प्रयुक्तस्य स्कूलशब्दस्य हिन्दीभाषायां काव्यशास्त्रस्य परिचयात्मकः ग्रन्थलेखकैः सम्प्रदाय इति अनुवादः कृतः। अतः रससम्प्रदायः, अलङ्कारसम्प्रदायः इत्यादि रूपेण प्रयोगः प्रचलितः। काव्यशास्त्रस्य सिद्धान्तानां वर्गीकरणं जातं। वस्तुतः सम्प्रदायशब्दः पन्थाद्यर्थे अपि प्रचलितः। अतः अनेन शब्देन विरोधस्य गन्धः आयाति। यद्यपि प्रस्थानशब्दः दर्शनशास्त्रादिषु प्रसिद्धः, किन्तु काव्यतत्त्वानि परस्परं पूरकाणि विद्यन्ते। अतः समग्रतया काव्यशास्त्रम् एकं प्रस्थानम् अस्ति। पूर्वैः लेखकैः काव्यशास्त्रसिद्धान्तानां वर्गीकरणं कृतम्। अतः यदि प्रस्थानशब्दः प्रयुज्यते तदा यस्य काव्यसिद्धान्तस्य अनेकैः आचार्यैः समर्थनं कृतं स प्रस्थाननाम्ना, यस्य एक एव कश्चित् आचार्यः समर्थकः स सिद्धान्तनाम्ना कथनीयः। तद्यथा अलङ्कारप्रस्थानं, रसप्रस्थानं, ध्वनिप्रस्थानं, रीतिसिद्धान्तः, वक्रोक्तिसिद्धान्तः तथा च औचित्यसिद्धान्त इति एवं कथनम् उचितं प्रतीयते। रसध्वनिप्रस्थाने गणितानां मम्मट विश्वनाथ पंडितराजानाम् अलङ्कारनिरूपणं तथा कथितानाम् अलङ्कारवादिनां वर्णनम् अतिशयते। तदा प्रस्थाननाम्ना वर्गीकरणं कियत् साधु इति सुधीभिः विचारणीयम्। वस्तुतः काव्यशास्त्रस्य एकः सिद्धान्तः अन्यस्य पूरक एव। इदानीं काव्याधिकरणं विचार्यते। काव्याधिकरणं वाग् एव प्रोक्तं। तद्यथा वत्सो वां मधुमद्वचो संसीत् काव्यः कविः। अत्र काव्यः पुल्लिङ्गे प्रयुक्तः उशनसः वाचकः। तद्वाग्वैशिष्ट्यं मधुमद्वचः अर्थान् मधुरा वाक् काव्यम् इति। यः कश्चन शब्दः वाक् एव इति बृहदारण्यके प्रतिपादितं, महाकविः कालिदासः वागर्थप्रतिपत्तये वागर्थाविव सम्पृक्तौ पार्वती परमेश्वरौ रघुवंशमङ्गलपद्ये नमति। शब्दशब्दः भेर्यादौ अपि अतिव्याप्तः। अतः वैदिकऋषिः मधुमद्वचो असंसीत् इति आदौ वाच एव अधिकरणत्वं स्वीकरोति। यतो हि वाचश्चत्वारः भेदाः परा पश्यन्ति मध्यमा वैखरीति रूपेण। उन्मेषानुभूतौ पश्यन्त्या अपि चेतसा स्मरणे योगदानं भवति। दण्डी पदावली इति अधिकरणं स्वीकरोति। यतो हि सुप्तिङन्तं पदमिति सूत्रेण भाषायां प्रयोगार्हं पदम् एव भवति। काव्यस्वरूपप्रतिपादने अधिकरणस्य अपि उल्लेखः अनिवार्यः। केवलं लोकोत्तरह्लादो वा चित्रमूर्तिनृत्यादौ अपि प्राप्यते। काव्य अधिकरण रूपेण आचार्यैः वाक्, पदावली, शब्दार्थौ, शब्दश्चेति प्रायशः प्रोक्तम्। आनन्दवर्धनः स्पष्टरूपेण काव्यलक्षणं न करोति, अन्यस्य लक्षणम् अवश्यम् उद्धरति। तत्र केचित् आचक्षीरन् शब्दार्थशरीरं तावत् काव्यम्, अन्ये ब्रूयुः प्रसिद्धप्रस्थानव्यतिरेकिणः काव्यप्रकारस्य काव्यत्वहानेः सहृदयहृदयाह्लादादि शब्दार्थमयत्वमेव काव्यलक्षणम् इत्यादयः। तथापि सरस्वती स्वादु तदर्थवस्तु निष्यन्दमाना महतां कवीनां
अलोकसामान्यमभिव्यनक्ति परिस्फुरन्तं प्रतिभाविशेषम् इत्यत्र सुस्पष्टरूपेण काव्याधिकरणं सरस्वतीं मनुते। ब्राह्मी तु भारती भाषा गिर्वाग्वाणी सरस्वतीत्यमरः। एवं वाचि अलोकसामान्याभिव्यक्तिः ध्वनिप्रकारो मनुते। एतादृशीं भारतीं मनुते यत्रार्थः शब्दो वा तं प्रतीयमानम् अर्थम् उपसर्जनीकृतस्वार्थौ व्यङ्क्तः काव्यविशेषः स ध्वनिरिति सूरिभिः कथितः भवतः। रसो ध्वनिश्च विभावानुभाव व्यभिचारी संयोगाद् रसनिष्पत्तिः इति भरतः प्रतिपादयति। अस्यां रसनिष्पत्तौ विभावादि संयोगात् सहृदये स्थितः रत्यादिस्थायी भावः शृङ्गाररसादिरूपेण अनुभूतः भवति। अत्र लोके यानि कारणानि कार्याणि सहकारीणि तानि चेत् नाट्यकाव्ययोः भवन्ति तदा विभावाः आलम्बनोद्दीपनरूपाः नायकनायिकोद्यानादिरूपाः अनुभावाः कटाक्षभुजाक्षेपादयः व्यभिचारिणः चिन्तादयः कथ्यन्ते। एवं तैः विभावाद्यैः सहृदये स्थितः स्थायी भावः शृङ्गाररसादिरूपेण व्यक्तः अभिव्यञ्जितः भवति। सरस्वती स्वादु तदर्थ इत्यादौ अलोकसामान्यम् अभिव्यनक्ति इत्येवम् एव आनन्दवर्धनेन अपि प्रत्यपादि। रसादिलक्षणस्त्वर्थः स्वप्ने अपि न वाच्यः। एवं वाच्यार्थस्य उपसर्जनीकृतत्वं तु ध्वनिकाव्यप्रकारे अपि भवति। रसात्मके काव्ये ध्वनिकाव्यप्रकारे च भेदः अयं विद्यते यत् रसे विभावानुभावव्यभिचारिभावसंयोगान्वितिः आवश्यकी, किन्तु ध्वनिकाव्ये एकस्मिन् पद्ये वाक्ये पदे प्रबन्धे चापि व्यङ्ग्यस्थित्या ध्वनिकाव्यता भवति। पुनश्च ध्वनेः भेदप्रभेदाः बहवः भवन्ति। विवक्षिता विवक्षितसंलक्षक्रम असंलक्षक्रमादिरूपेण वस्त्वलङ्काररसादिरूपेण ध्वनेः व्यापकत्वं वरीवर्ति। नाट्यदिशा विशेषरूपेण रसस्य अन्वितिः साधीयसी, किन्तु लघुवाक्ये तदन्वितिः न भवति। ध्वनिना वस्तु अलङ्कार रस वाक्यपदादीनि सर्वाणि गर्भीकृतानि। अतः श्रव्यकाव्यादीनाम् अनुभूतौ ध्वनिः काव्यस्य महनीयं तत्त्वं सिद्ध्यति। ध्वनितत्त्वे पूर्वप्रतिपादितानां समेषां काव्याह्लादकतत्त्वानां समादरः सन्निविष्टः अस्य अनुपमं वैशिष्ट्यं बिभर्ति। ध्वन्यालोकग्रन्थस्य प्रतिपाद्याः विषयाः। ध्वन्यालोके 4 उद्योताः सन्ति। तेषु 39,100 सन्ति। वृत्तौ अपि महत्त्वपूर्णेन मार्मिक आलोचनात्मकेन विवेचनेन ध्वनिसिद्धान्तस्य प्रतिपादनं कृतम्। ग्रन्थोपरि महत्त्वपूर्णा व्याख्या लोचननाम्नी श्रीमदभिनवगुप्तस्य विद्यते। आधुनिक आचार्येषु आचार्यरेवाप्रसादद्विवेदिनः ग्रन्थः आनन्दवर्धनः इति हिन्दीभाषायां प्रणीतः अत्यन्तम् उपयोगी वर्तते। काव्यशास्त्रीयेषु सिद्धान्तेषु सर्वाधिकः महत्त्वपूर्णः सिद्धान्तः ध्वनिसिद्धान्त एव अस्ति, यस्य प्रस्थापनपरमाचार्य आनन्दवर्धनः अस्ति। अस्य ग्रन्थस्य ध्वन्यालोकस्य प्रतिपाद्यविषयविभाजनम् एवं कर्तुं शक्यते। प्रथमोद्योतस्य प्रमुखाः विषयाः सन्ति। सर्वादौ मङ्गलाचरणं, स्वेच्छाकेसरिणः स्वच्छच्छायायासितेन्दवः, त्रायन्तां वो मधुरिपोः प्रपन्नार्तिच्छिदो नखाः। प्रतिज्ञावाक्यं काव्यस्यात्मा ध्वनिरिति बुधैर्यः समाम्नात पूर्वः तस्या भावं जगदुरपरे भाक्तमाहुस्तमन्ये। केचिद्वाचां स्थितं विषये तत्त्वमूचुस्तदीयं तेन ब्रूमः सहृदयमनः प्रीतये तत्स्वरूपम्। अभाववादस्वरूपं, भाक्तवादस्वरूपं, अलक्षणीयतावादस्वरूपं, पुनः ध्वनिनिरूपणप्रयोजनं भूमिकारूपेण
प्रतीयमानार्थनिरूपणं। द्वितीयकारिकातः द्वादशीं कारिकां यावत् काव्यात्मरूपसहृदयश्लाघ्यस्य अर्थस्य वाच्यप्रतीयमानार्थभेदौ काव्ये वाच्यस्य स्वरूपं वाच्यात् पृथक् प्रतीयमानार्थस्वरूपं प्रतीयमानस्य भेदाः प्रथमभेदवस्तुस्वरूपस्य उदाहरणं प्रतीयमानस्य अलङ्कार रस रूप भेदयोः स्वरूपं प्रतीयमानार्थ एव वास्तविकः काव्यात्मा प्रतीयमानार्थ एव महाकविप्रतिभायाः प्रकाशकं प्रमाणं प्रतीयमान अर्थबोधस्य साधनं काव्ये वाच्यव्यतिरेकिणः प्रतीयमानस्य प्राधान्यं वाच्यस्य योजना प्रतीयमानज्ञाने उपायनरूपा वाच्यज्ञानपूर्वकं प्रतीयमानस्य ज्ञानं यथा पदार्थात् वाक्यार्थः प्रतीयते अथवा यथा पदार्थात् वाक्यार्थप्रतीतिर्भवति तथैव वाच्यार्थात् प्रतीयमानार्थोऽवगम्यते। ध्वनिकाव्यलक्षणं यत्रार्थः शब्दो वा तमर्थमुपसर्जनीकृतस्वार्थौ व्यङ्क्तः काव्यविशेषः सद्ध्वनिरिति सूरिभिः कथितः। ध्वनेः अभाववादिनाम् उत्तरं समासोक्त्यादि स्फुटव्यङ्ग्यार्थयुक्त अलङ्कारेषु ध्वनेः अन्तर्भावस्य निषेधः। ध्वनिसिद्धान्तस्य मूलं स्रोतः भक्तिध्वन्योः स्वरूपे भेदः भक्त्या बिभर्तिनैकत्वं रूपभेदादेयं ध्वनिः अतिव्याप्ते रथाव्याप्ते न चासौ लक्ष्यते तया। लावण्यादि शब्दाः ये अन्यत्र रूढाः काव्ये प्रयुक्ताः सन्तः अपि ध्वनेः विषयाः न भवन्ति। मुख्यां वृत्तिम् अभिधां परित्यज्य गुणवृत्त्या लक्षणया यत्र अर्थबोधः तत्र प्रयोजनेपि शब्दः असमर्थः न भवति। लक्षणावादस्य खण्डनं वाच्यकत्वाश्रयेणैव गुणवृत्तिर्व्यवस्थिता व्यञ्जकत्वैकमूलस्य ध्वनेः स्याल्लक्षणं कथम् अर्थात् ध्वनिः अन्यत् वस्तु लक्षणा गुणवृत्तिः च अन्यद् वस्तु। गुणवृत्तिः क्वचित् ध्वनिभेदस्य उपलक्षणं भवितुम् अर्हति अथवा अन्यैः यदि ध्वनिलक्षणं कृतं तर्हि ध्वनिसिद्धान्तकर्तुः पक्षस्य संसिद्धिः एव। द्वितीयोद्योतस्य मुख्याः विषयाः। द्वितीयोद्योते ध्वनेः व्यङ्ग्यमुखेन भेदाः प्रतिपादिताः सन्ति। अविवक्षितवाच्यस्य द्वौ भेदौ तदुदाहरणं च। विवक्षितवाच्यस्य द्वौ भेदौ आङ्ग्यरूपरसाद्यसंलक्षक्रमरूपः आत्मा रसवदलङ्काराद् असंलक्षक्रमध्वनेः पार्थक्यं रसवदादि अलङ्करणस्य शुद्धस्य संकीर्णतायाः च उदाहरणं। ध्वनेः रसवदादि अलङ्कारक्षेत्रस्य विवेकः। रसादिसम्बन्धेन गुणालङ्कारयोः काव्ये स्थितिः। माधुर्यशृङ्गाररसादिसम्बन्धः। ओजः गुणस्य रौद्रादिसम्बन्धः। रौद्रादिप्रकाशकौ वाक्यवाच्यार्थौ प्रसादगुणस्वरूपं सम्बन्धस्य शृङ्गारे श्रुतिदृष्टादिदोषत्वं। विवक्षिताभिधेयस्य ध्वनिकाव्यस्य रसादेः आनन्त्यं रसालङ्कारयोः सम्बन्धप्रतिपादनं। शृङ्गारः अनुप्रासश्च शृङ्गारयमकसम्बन्धः। रसप्रधानध्वनिकाव्ये अलङ्कारयोजनाविधिः। रसप्राधान्ये अन्यालङ्काराणां स्थानं। शृङ्गारप्रधानध्वनौ रसव्यञ्जकालङ्कारयोजना। रूपकालङ्कारयोजनायाः सोदाहरणं समीक्षा। विवक्षितान्यपरवाच्यसंलक्षक्रमध्वनेः शब्दार्थशक्तिमूलकौ भेदौ। शब्दशक्तिमूलके ध्वनौ श्लेषे च भेदः उदाहरणम्। असंलक्षक्रमध्वनेः श्लेषविरोधयोः सम्बन्धः। श्लेषसंलक्षक्रमव्यङ्ग्यसम्बन्धः। विरोधालङ्कारध्वनिकाव्यसम्बन्धः। व्यतिरेकध्वनिसम्बन्धः। अर्थशक्त्युत्थध्वनेः सोदाहरणं विवेचनम्। अर्थव्यञ्जकतायां ध्वनेः अविषयता। अर्थशक्त्युत्थे व्यञ्जकार्थः स्वतः सम्भवी। कविप्रौढोक्तिश्च व्यङ्ग्य अलङ्कारप्राधान्ये ध्वनित्वं प्रधानव्यङ्ग्यनाम्ना ध्वनेर्नाम सोदाहरणम्। अलङ्कारध्वनेः प्रयोजनीयत्वं। वस्तुनः अलङ्कारव्यङ्ग्ये ध्वनिः अलङ्कारादलङ्कारव्यङ्ग्ये ध्वनित्वं ध्वन्याभासः। पुनः तृतीयोद्योतस्य मुख्याः विषयाः। द्वितीयोद्योते व्यङ्ग्यमुखेन ध्वनेः स्वरूपं सोदाहरणं प्रतिपाद्य तृतीयोद्योते व्यञ्जकमुखेन ध्वनिभेदाः प्रतिपादिताः सन्ति। अविवक्षितवाच्यस्य पदवाक्यप्रकाशता तदन्यस्यानुरणनरूपव्यङ्ग्यस्य च ध्वनेः। ध्वनिकाव्ये पदव्यञ्जकता समर्थनम्। असंलक्षक्रमध्वनौ वर्णपद पदावयव
वाक्यानां व्यञ्जकत्वं सङ्घटनस्य व्यञ्जकतास्वरूपं गुणाश्रितसङ्घटनायाः रसादिव्यञ्जकत्वं गुणसङ्घटनयोः आश्रयनिर्णयः सङ्घटनानियामक वक्तृवाच्यौचित्यं सङ्घटनानियामक काव्यविषयभेदः गद्ये अपि पद्योक्त औचित्यसङ्घटनानियामकत्वं रसविषयोः अपेक्षया अपि सङ्घटनानियमने परिवर्तनं प्रबन्धस्य रसादिव्यञ्जकता हेतवः विभावादि औचित्ययोजना रसोचितकथांशस्य उत्प्रेक्षा रसाभिव्यक्तये सन्धिसन्धङ्ग्यघटनं रसस्य यथावसरम् उद्दीपनं प्रशमनम् अनुसन्धानञ्च अलङ्कारस्य अनुपायोजनं विवक्षितान्यपरवाच्यध्वनित्वस्य संलक्ष्यक्रमभेदः अपि वर्णितः सुप्तिङादिमाध्यमेन रसादिव्यञ्जनं न्यक्कारो ह्ययमेव मे जदरयः इत्यादि उदाहरणं सुबादि रसादिव्यञ्जकतायाः शङ्कासमाधानं प्रबन्धमुक्तरचनासु रसादिविरोधपरिहारः रसविरोधितत्वानि काव्ये रसनिबन्धनमहत्त्वं मुख्या व्यापारविषयाः इत्यादि चत्वारः परिकरश्लोकाः। अन्तिमभागे वाल्मीकिव्यासमुख्याश्च ये प्रख्याताः कवीश्वराः तेषाम् अभिप्रायवाह्यः अयं नास्याभिदर्शितो नयः विरोधिनः रसस्य अङ्गरूपेण स्थापने विरोधपरिहारः प्रसिद्धेऽपि प्रबन्धानां नानारसनिबन्धने एको रसोऽङ्गीकर्तव्यः तेषामुत्कर्षमिच्छतः अर्थात् एकस्य रसस्य मुख्यत्वेन निर्देशः अंगरसस्य समक्षं भिन्नरसपरिपोषाभावे विरोधपरिहारः एकाश्रयविरोधिनः रसस्य विरोधपरिहारः रसनैरन्तर्यविरोधपरिहारः शृङ्गाररसस्य विरोधाविरोधः आवश्यकः शृङ्गाररसस्य विरुद्धरसेन सम्बन्धः यदा कदा निर्दोषः रसविरोधविचारस्य फलं रसदृष्ट्या वाच्यवाचकयोजना भरतादिमते वृत्तयः वाच्यवाचकयोः रसादिव्यञ्जकतायां क्रमादिविचारः व्यञ्जकत्वं व्यञ्जकत्ववाचकत्वभेदः व्यञ्जकत्वं गुणवृत्तिश्च व्यञ्जकत्वम् औपाधिकधर्मः वाचकत्वञ्च नियतधर्मः वैयाकरणमते व्यञ्जकत्वं नैयायिकमते व्यञ्जकत्वं गुणीभूतव्यङ्ग्यकाव्योदाहरणं व्यङ्ग्ययुक्तः अर्थालङ्कारः अपि गुणीभूतव्यङ्ग्यप्रकारः सालङ्कारकाव्येऽपि व्यङ्ग्यार्थस्य महत्त्वं काकुव्यङ्ग्यः अपि गुणीभूतव्यङ्ग्यः गुणीभूतव्यङ्ग्यः न ध्वनिः मन्तव्यः गुणीभूतव्यङ्ग्यः अपि पर्यवसायिनः रसस्य दृष्ट्या ध्वनिः एव वाच्यव्यङ्ग्ययोः प्राधान्याप्राधान्यविवेकः अनिवार्यः चित्रकाव्यविवेचनं काव्ये व्यङ्ग्यार्थस्य रसस्य च अनिवार्यता ध्वनिगुणीभूतव्यङ्ग्यस्य तथा च अलङ्कारस्य संकरसंसृष्टिसम्बन्धेन काव्यप्रकारस्य अनेकता ध्वनिप्रकारानन्त्यं रीतीनां कल्पने कारणं ध्वनेः अज्ञानता ध्वनिबोधे वृत्तीनां निष्प्रयोजनत्वं ध्वनेः अलक्षणीयतावादस्य पुनर्दूषणं ध्वनेः अलक्षणीयतावादे बौद्धमतस्य अपि खण्डनं चतुर्थोद्योतस्य विषयाः पूर्वेषु त्रिषु उद्योतेषु ध्वनि विप्रतिपत्तिं निरासार्थं ध्वनिं सप्रपञ्चं निरूप्य अस्मिन् चतुर्थे उद्योते तस्य ध्वनेः अन्यप्रयोजनं निरूपितं विद्यते ध्वनेः यः स गुणीभूतव्यङ्ग्यस्याध्वा प्रदर्शितः अनेनानन्त्यमायाति कवीनां प्रतिभागुणः ध्वनिप्रतिपादनस्य हेतुः अस्ति कविप्रतिभायाः आनन्त्यं रसयोजनया प्राक्तनं वस्तु अपि नूतनत्वम् एति रसमयीं रचनां प्रति कवेः अवधानता अनिवार्या प्रबन्धेऽङ्गीरसः एक एव भवतु यथा रामायणे करुणो रसः महाभारते शान्तो रसः रसाश्रयेण अलङ्कारं विनापि काव्यशोभा वृद्धिः गुणीभूतव्यङ्ग्य आश्रयेणापि काव्यस्य नूतनत्वं वाच्यार्थ अपेक्षयापि अर्थानन्त्यम् अन्यकविभिः सह संवादः इमे विषयाः सम्पूर्णे ध्वन्यालोके निरूपिताः सन्ति इदानीं विषयसङ्ग्रहः प्रस्तूयते हिन्दीभाषाभाषिणः प्रायः अङ्गदरावणसंवाद प्रभृतिवाक्येषु संवादशब्दस्य प्रयोगं सम्भाषणार्थे कुर्वन्तो दृश्यन्ते किन्तु संस्कृतभाषायां
संवादस्य अर्थः तथा न विद्यते। संस्कृतभाषायाम् एकस्य कथनस्य पुनः अन्येन तथैव कथनं संवादः कथ्यते। काव्येषु क्वचित् अन्यकवेः रचनायाः भावं गृहीत्वा नूतनः कविः काव्यं रचयति। तत्र यदि नूतनत्वं रमणीयता च विद्येते तत्र आनन्दवर्धनो दोषं न मनुते। ध्वन्यालोकानुसारेण ध्वनेः भेदाः ये भवन्ति तेषु व्यञ्जनाव्यापारदृष्ट्या भेदाः, व्यङ्ग्यार्थदृष्ट्या भेदाः, व्यञ्जकशब्ददृष्ट्या भेदाः प्रतिपादिताः सन्ति। वस्तुतः आनन्दवर्धनाचार्यः ध्वनेः एवं विधान् भेदान् प्रतिपाद्य एवं प्रतिपादयितुं वाञ्छति यत् सर्वत्र ध्वनेः प्रभावः वर्तते। सम्पूर्णेऽपि काव्ये ध्वनेः वैविध्यं द्रष्टुं शक्यते। तत्र शब्दोऽपि व्यञ्जकः भवति, तत्र पदमपि व्यञ्जकं भवति, तत्र अर्थोऽपि व्यञ्जकः भवति। एवं प्रकारेण ध्वनेः बहुविधत्वं तेन ध्वन्यालोके प्रतिपादितमस्ति। धन्यवादः।